దిశంకరాచారు్యులు వారు రచించినటువంటి శ్రీదేవి అపరాధ క్షమాపణ స్తోత్రం శరణాగత అపరాధక్షమాపణస్తోత్రగదదీనార్తపరిత్రాణపరాయణే సర్వ్యార్తిహరే దేవి నారాయణి నమోస్ శ్రీమాత్రే నమ క్షమాపణ స్తోత్రం न मन्त्रम् नो यन्त्रम् तदपि च न जाने स्तुतिमहो न चाह्वानम् ध्यानं तदपि च न जाने स्तुतिकथाः न जाने मुद्रास्ते तदपि च न जाने विलपनम् परं जाने मातस्त्वदनुसरणम् क्लेशहरणम् विधेरज्ञानेन द्रविणविरहेणा लसतया विधेया शक्यत्वात्तव चरणयोर्यात्स्युतिरभूत् तदेतत्क्षन्तव्यम् जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्याम् पुत्रास्ते जननि बहवः सन्ति सरलाः परम् तेषाम् मध्ये विरलतरलोऽहम् तव सुतः मदीयोयम् त्यागः तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मातस्तव चरण सेवा नरचिता नवादत्त देवी द्रविणमी भूजस्तव मैया तथा तम स्नेह कुपुत्रो जाएत क्वचिदी कुमता नवती परित्यक्ता देवा विविधविधसेवा कुलतया मया पञ्चाशीतेः अधिकमपनीते तु वयसि इदानीं चेन्मातस्तव यदि कृपानापि भविता निरालम्बोलम्बोदरजननिकं यामि शरणम् स्वपाको जल्पाको भवति मधुपाकोपमगिरा निरातङ्को रङ्को विहरति चिरङ्को टिकनकैः तवापर्णे कर्णे विशति मनुवर्णे फलमिदं जनः को जानीते जननि जपनीयम् जपविधौ चिताभस्मालेपो गरलमशनम् दिक्पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपतिः कपाली भूतेशो भजति जगदीशैकपदवीम् भवाणि त्वत्पाणिग्रहण फलमिदम् न काङ्क्षा भव विभववाञ्छापि जनमेन विज्ञानापेक्ष शशिमुखि सुखेच्छापि न पुनः तस्त्वाम् संयाचे जननि जननम् यातु मम वै मृडानि रुद्राणि शिव शिव भवानीति जपतः नाराधितासि विधिना विविधोपचारैः किम् रूक्षचिन्तनपरैर्नकृतम् वचोभिः स्यामे त्वमेव जति किञ्चन मय्यनाथे धत्से कृपामुचितमम्बपरन्तवैव आपत्सुमग्नः स्मरणम् त्वदीयम् करोमि दुर्गे करुणार्णवे शिवे नैतच्चठत्वं मम भावयेजेथाः क्षुधा तृषार्ता जननीं स्मरन्ति जगदम्बविचित्रमत्र किम् परिपूर्णा करुणास्ति चेन्मयि अपराधपरम् परा परम् न हि माता समुपेक्षते सुतम् मत्समः पादकी नास्ति त्वत्समान हि ఏం జ్ఞాన తథా తురుణ శ్రీదేవి స్తోత్రం సంపూర్ణం హరి శ్రీదేవి అపరాధక్షమాపణస్తోత్రాన్ని నిత్యం అందరూ కూడా పారాయణ చేసి అమ్మవారి అనుగ్రహాన్ని పొందుతారని ఆశిస్ ధూళిపాల ఫలిశర్మ స్వస్తి